अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। संसदि अनेकानि प्रमुखविधायिकार्याणि सन्ति सूचीबद्धानि। वामपन्थोग्रवादात् मुक्तये क्रियमाणेषु प्रयासेषु लोकसभायां भवेत् विशिष्टा चर्चा। तत्रैव राज्यसभायां केन्द्रीयसशस्त्रारक्षिबलसम्बद्धं विधेयकं चर्चायाः अनन्तरं पारितं कर्तुं भवेत् उपस्थापितम्। प्रधानमंत्री नरेंद्र मोदी मेरा बूथ सबसे मजबूत इत्याख्यस्य संवादस्य अन्तर्गतम् असम पुदुचेरी इत्यनयोः प्रदेशयोः भाजपा कार्यकर्तॄन् सम्बोधयेत्। नमो ऐप इति तन्त्रांशमाध्यमेन संयुक्ताः भवेयुः कार्यकर्तारः। ऊर्जापूर्तिं सुरक्षितां कर्तुं केन्द्रप्रशासनस्य विशिष्टः पदक्षेपः। सार्वजनिकवितरणप्रणाल्याः अन्तर्गतं पुनः समारब्धं भवेत् केरोसीन् इति तैलस्य वितरणम्। 21 राज्येषु प्रवर्तिता स्यात् विशेषव्यवस्था। प्रशासनेन एतत्सम्बद्धा अधिसूचना प्रकाशिता अस्ति। विधानसभा निर्वाचनेभ्यः पूर्वं नैर्वाचनिकसङ्गरः तीव्रीभूतः। पश्चिमबङ्गालराज्ये निर्वाचनायोगेन कृतम् आरक्ष्याधिकारिणां स्थानान्तरणम्। पश्चिमबङ्गालराज्ये प्रथमाचरणार्थम् अथ च तमिलनाडुराज्ये अद्य प्रभृति आरब्धा भवेत् नामाङ्कनप्रक्रिया। ईरान देशस्य संयुक्तराज्य अमेरिकादेशं प्रति पन्थाह्वानम्। ईरान देशेन कथितं सम्भावितानाम् अभियानानां कठोरं प्रत्युत्तरं दद्मः। यमन देशस्य प्रवेशेन सङ्कटम् इतोपि गभीरं जातम्। हूती विद्रोहिणाम् इस्राएल देशे कृतेन आक्रमणेन तैलमूल्यम् अभिवृद्धम्। संसदः वित्तसङ्कल्पनासत्रस्य द्वितीयचरणस्य अन्तर्गतम् अद्य लोकसभायाः कार्याचरणं प्रश्नकालेन समं सञ्चालितं भवेत्, यत्र विभिन्नैः मन्त्रालयैः समं सम्बद्धाः प्रश्नाः उत्थापिताः भवेयुः। तदनुसारं शिक्षा, वित्त, जलशक्ति, श्रम, पर्यावरण, युवप्रकरणसम्बद्धानि प्रतिवेदनानि सदनपटले स्थापितानि भवेयुः। तत्रैव राज्यसभायाम् अद्य अनेकानि महत्त्वपूर्णानि विधायिकार्याणि सूचीबद्धानि सन्ति। राज्यसभायां केन्द्रीयमन्त्री पङ्कजचौधरी इत्यसौ भारतस्य नियन्त्रकमहालेखापरीक्षकस्य अर्थात् CAG इत्यस्य विविधानि प्रतिवेदनानि सदने प्रस्तुतानि कुर्यात्। एतेन सममेव राज्यसभायां प्रश्नकालः अपि आयोजितः भवेत्, यत्र सदस्याः प्रशासनसमक्षं विभिन्नान् प्रश्नान् उपस्थापयेयुः। अपरत्र विधायिकार्यस्य अन्तर्गतम् ऐषमः केन्द्रीयसशस्त्रारक्षिबलसंशोधनविधेयके अग्रे चर्चा सारिता भवेत्। प्रधानमन्त्री अथ भाजपा इत्येतस्य दलस्य वरिष्ठनेता नरेंद्र मोदी अद्य मेरा बूथ सबसे मजबूत इति संवादमाध्यमेन नमो ऐप इत्येतस्य तन्त्रांशस्य माध्यमेन असम पुदुच्चेरी इत्यनयोः प्रदेशयोः कार्यकर्तॄन् सम्बोधयेत्। जनसञ्चारपटले प्रधानमन्त्री लिखितवान् यत् वर्षदशके असमराज्येन अधिगता प्रगतिः सर्वेषां सम्मुखमस्ति। तत्रैव डबल इंजन इत्येतेन संयुतेन NDA प्रशासनेन विगतेषु 5 वर्षेषु पुदुच्चेरी प्रदेशानां जनानाम् आकाङ्क्षाः सम्पूरिताः इति। प्रधानमन्त्री नरेंद्र मोदी गतदिने केरलं राज्यस्य पालक्कड इत्यत्र जनसभाम् एकां सम्बोधितवान्। एप्रिल मासस्य 9 दिनाङ्के राज्ये एतस्मिन् जायमाने विधानसभानिर्वाचने NDA इत्येतस्याः प्रत्याशिनां समर्थने प्रधानमन्त्री मोदी तत्र प्रचारं कृतवान्। प्रधानमन्त्री तत्र उक्तवान् यत् केरलं राज्यस्य मतदातारः LDF, UDF इत्यनयोः दलयोः कुशासनेन व्याकुलाः सन्ति, अथ तेषां प्रवृत्तिः भाजपा इत्यस्य नेतृत्वयुतस्य NDA इत्यस्य पक्षे अस्ति इति। कुछ साल LDF वाले सरकार चलाएंगे, अपनी जेबें भरेंगे, उसके बाद UDF वाले आकर लूटेंगे। इनके इस गठजोड़ में हमारा केरलम उलझकर रह गया है।
असमराज्ये विधानसभानिर्वाचनार्थं सज्जताः तीव्रीभूताः। एतस्मिन्नेव क्रमे केन्द्रीय गृहमन्त्री अमितशाहः असमराज्यस्य सोनितपुरे उपस्थितां जनसभां सम्बोधितवान्। असमराज्यम् अवैधप्रवेशकमुक्तं कर्तुम् अमितशाहः जनतया आगामि पञ्चवर्षीय भाजपा इत्येतस्य प्रशासनं तत्र निर्मातुम् आग्रहम् अपि अकरोत्। तत्रैव केन्द्रीय गृहमन्त्री अमितशाहः राहुल गान्धिम् आलक्ष्य वाक्प्रहारम् अपि कृतवान्। असौ उक्तवान् यत् समस्ते देशे SIR अर्थात् गहन पुनरीक्षण प्रक्रिया भवति इति, अथ राहुल गान्धिः अस्याः प्रक्रियायाः विरोधं करोति इति। अभी देश भर में SIR हो रहा है। ये राहुल बाबा एंड कंपनी SIR का विरोध कर रही है। एक गोगाई कभी आए तो पूछना इसको क्यों SIR का विरोध कर रहे हो। ये आसाम के युवा मुझे बताए, देश भर की सूची से घुसपैठिए को मतदान सूची से, मतदाता सूची से घुसपैठिए को निकालना चाहिए या नहीं निकालना चाहिए भाई। विधानसभा निर्वाचनेभ्यः पूर्वं नैर्वाचनिकसङ्गरः तीव्रीभूतः अस्ति। पश्चिमबङ्गालराज्ये तावत् निर्वाचनायोगेन आरक्ष्याधिकारिणां स्थानान्तरणम् एतदालक्ष्य कृतमस्ति। पश्चिमबङ्गालराज्ये प्रथमचरणार्थम् अथ च तमिलनाडुराज्ये अद्य प्रभृति नामाङ्कनप्रक्रिया समारब्धा भवेत् इति सूचना। दिल्ल्यां फिक्की लेडीज़ ऑर्गनाइजेशन इत्याख्यस्य संघटनस्य 24तमस्य वार्षिकसम्मेलनस्य भव्यतया शुभारम्भः अभवत्। फिक्की फेडरेशन हाउस इत्यत्र समायोजिते एतस्मिन् महत्वपूर्णे कार्यक्रमे देशस्य नीतिनिर्मातारः, उद्योगजगतः दिग्गजाः अथ श्रेष्ठमहिलाः सम्मिलिताः अभवन्। एतत् हि वार्षिकं सम्मेलनं विकसित भारत एट 2047 इत्येतस्य लक्ष्यस्य अन्तर्गतं महिलानेतृत्वयुते विकासे अथ नवाचारे केन्द्रितमस्ति। एतस्मिन् हि सम्मेलने महिलोद्यमिता, AI आधारित विकास, कौशलविकास, क्षमतानिर्माण सदृशेषु विविधेषु प्रसङ्गेषु गभीरा चर्चा सञ्जायते। वाजपेयी दलस्य राष्ट्रीय अध्यक्षः नितिन नवीनः असमराज्यस्य डिब्रूगढ़ इत्यत्र सामान्यैः जनैः सह मन की बात इत्यस्य कार्यक्रमस्य 23अधिकैकशततमम् अङ्कं श्रुतवान्। असौ कथितवान् यत् प्रधानमन्त्री मोदी विभिन्नविषयेषु चर्चापुरस्सरं क्षेत्रविशेषेण समाजेन च सम्बद्धान् विभिन्नान् प्रयासान् तत्र प्रशंसितवान्। सहैव वैश्विकस्तरे या स्थितिः अस्ति तामालक्ष्य स्पष्टतया विज्ञापितवान् यत् अस्माकं देशे स्थितिः सामान्या अस्ति। प्रधानमन्त्री जनान् आश्वस्तवान् यत् प्रशासनं देशवासिनां प्रत्येकमपि आवश्यकतानां पूर्तये चिन्तनं कुरुते इति। छत्तीसगढ़ राज्यस्य मुख्यमंत्री विष्णुदेवसायः प्रधानमन्त्रिणः नरेन्द्रमोदिनः लोकप्रियं मासिकं मन की बात इत्याख्यं रेडियो कार्यक्रमं श्रुतवान्। मुख्यमंत्री एतं कार्यक्रमं राष्ट्रनिर्माणार्थं प्रेरकं संसूचितवान्। असौ उक्तवान् यत् एषः कार्यक्रमः देशे जायमानेभ्यः संवर्धनपरेभ्यः नवाचारेभ्यः जनप्रतिभागितायै च राष्ट्रियं मञ्चं प्रददाति। अनेन समाजे नूतनोर्जायाः सञ्चारः भवति। मुख्यमंत्री विशेषरूपेण कोरिया जनपदस्य जलसंरक्षणप्रारूपं प्रशस्तवान्, यस्मिन् सन्दर्भे प्रधानमंत्री नरेन्द्र मोदी मन की बात इत्याख्ये कार्यक्रमे विज्ञापितवान्। असौ उक्तवान् यत् एषः जलसंरक्षणपरः पदक्षेपः अधुना भूगतजलस्तरस्य परिष्करणे उदाहरणभूतः जातः इति। प्रधानमंत्री नरेन्द्र मोदी मन की बात इत्यस्य कार्यक्रमस्य 32अधिकैकशततमे अंके तेलंगाना राज्यस्य कृषिच्छात्रस्य कोटला रघुवीर रेड्डी इत्यस्य प्रशंसनं कृतवान्। रघुवीर रेड्डी इत्यसौ मेरा युवा भारत इत्याख्ये पटले आयोजितायां बजट क्वेस्ट प्रतियोगितायां कृषककल्याणेन राष्ट्रविकासः इत्येतस्मिन् विषये स्वविचारान् प्रस्तुतवान् आसीत्। तत्र असौ आधुनिककृषिसम्बद्धेषु प्रविधिषु विशेषम् अवधानं कृतवान्। प्रधानमन्त्री तदीयम् अवगमनशक्तिं चिन्तनं च प्रशस्तवान्। प्रधानमन्त्रिणा आप्तायां प्रशंसायां रघुवीर रेड्डी प्रसन्नताम् अभिव्यक्तवान्। असौ उक्तवान् यत् एतेन अहम् इतोपि प्रेरितः जातः, अग्रे च इतोपि सुष्ठु कर्तुम् ऊर्जां प्राप्तवान् इति। केन्द्रीय मंत्री पीयूष गोयलः कैमरून इत्येतस्य याओण्डे स्थले मत्स्यपालनक्षेत्रसम्बद्धे अनुदानसत्रे आयोजिते WTO इत्येतस्य 14 मन्त्रिस्तरीयसम्मेलने सम्मिलितः अभवत्।
एतस्मिन् अवधौ असौ भारतसम्बद्धं सन्तुलनम् अथ जनकेन्द्रितं दृष्टिकोणं तत्र अभिव्यक्तवान्। ईरान देशस्य संयुक्तराज्य अमेरिकादेशं प्रति पन्थाह्वानं प्रकाशितं गतम्। ईरान देशेन कथितं सम्भावितानाम् अभियानानां कठोरं प्रत्युत्तरं वयं दद्मः। तावत् यमन देशस्य प्रवेशेन सङ्कटमितोपि गम्भीरं जातमस्ति। हूति विद्रोहिणाम् इस्रायेल देशे कृतेन आक्रमणेन तैलमूल्यम् अभिवृद्धम् अस्ति इति ज्ञातव्यः विषयः। छत्तीसगढ़ राज्ये प्रवर्तमानायां खेलो इंडिया ट्राइबल गेम्स प्रतियोगितायां कर्नाटक राज्यस्य प्रभुत्वम् आगतम्। तत्र 15 स्वर्णपदकानि समर्ज्य राजते प्रथमे स्थाने कर्नाटक राज्यम्। ओडिशा राज्यं च तावत् द्वितीये स्थाने, तृतीये च स्थाने अरुणाचलप्रदेशस्य क्रीडकाः स्पर्धन्ते इति विशेषः। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।